शिव शक्त्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहर विरिञ्चादिभिरपि प्रणतुम् स्तोतुम् वा कथमकृत पुण्यः प्रभवति अविद्यानां अन्तःस्थिमिर मिहिर द्वीपनगरी जडानां चैतन्य स्तबक मकरंद श्रुतिझरी दरिद्राणां चिंतामणि गुणनिका जन्म जलधौ निमग्नानां दंष्ट्रां मुररिपु वराहस्य भवति प्रकटित वराभीत्य भिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं
शरण्ये लोकानां तव हि चरणावेव निपुणम्। मूलाधारे कमपि